हरिः ओम श्री गुरुभ्यो नमः. These shlokas are recorded by separating the stanza word by word for easy learning. Please share your feedback in the comment. Kindly subscribe and share to others. Om Namo Bhagavate Vasudevaya. Om Namo Narayanaya. श्रीमन्नारायणीयं दशकं 32 श्लोका 3. क्षिप्तं जले त्वां चकितं विलोक्य क्षिप्तं जले त्वां चकितं विलोक्य निन्ये अम्बुपात्रेण मुनिः स्वगेहं क्षिप्तं जले त्वां चकितं विलोक्य निन्येम्बुपात्रेण मुनिः स्वगेहं क्षिप्तं जले त्वां चकितं विलोक्य निन्येम्बुपात्रेण मुनिः स्वगेहं स्वल्पैः अहोभिः कलशीं च कूपं स्वल्पैरहोभिः कलशीं च कूपं वापीं सरश्च आनशिषे विभो त्वं वापीं सरश्चानशिषे विभो त्वं स्वल्पैरहोभिः कलशीं च कूपं वापीं सरश्चानशिषे विभो त्वं स्वल्पैरहोभिः कलशीं च कूपं वापीं सरश्चानशिषे विभो त्वं क्षिप्तं जले त्वां चकितं विलोक्य निन्येम्बुपात्रेण मुनिस्वगेहं स्वल्पैरहोभिः कलशीं च कूपं वापीं सरश्चानशिषे विभो त्वं क्षिप्तं जले त्वां चकितं विलोक्य निन्येम्बुपात्रेण मुनिस्वगेहं स्वल्पैरहोभिः कलशीं च कूपं वापीं सरश्चानशिषे विभो त्वं क्षिप्तं जले त्वां चकितं विलोक्य निन्येम्बुपात्रेण मुनिस्वगेहं स्वल्पैरहोभिः कलशीं च कूपं वापीं सरश्चानशिषे विभो त्वं क्षिप्तं जले त्वां चकितं विलोक्य निन्येम्बुपात्रेण मुनिस्वगेहं स्वल्पैरहोभिः कलशीं च कूपं वापीं सरश्चानशिषे विभो त्वं